सेतन्तगोष्ठैर्नजन्ध्वस्मे प्रजापतेः पुररूपा इह स्युः इन्द्राय पूर्वे रुषसो दुहानाः इन्द्रो यज्वने प्रणते च शिक्षते उपेत्तदाति न स्वं मुषायते भूयो भूयो रजमिदस्य वर्धयन् अभिन्ने खिल्ले न दधाति देवयो न तानशन्ति न दभाति तस्करः नैना अमित्रो व्यधिराधधर्षदे देवागुश्चयाभिर्यजते तदाति च ज्योगित्ताभिः सचते गोपतिः सह न ता अर्वा रेणुककाटो अश्नुते न सग्गुस्कृतत्रमुपयन्ति ता अभि गुरुगायमभयं तस्य ता अनु गावो मर्त्यस्य विचरन्ति यज्वनः गावो भगो गावइन्द्रो मे अच्छाद गावः सोमस्य प्रथमस्य भक्षः इमाया गावः सजना स इन्द्रः इच्छामि द्रुधा मनसा चितीन्द्रं यूयं गावो मेध यथा कृषिञ्चतो अश्लीलञ्चित्कृणुथा सुप्रतीकं भद्रं गृहं कृणुत भद्रवाचः बृहद्वो विजमुच्यते सभासो प्रजापतेः सूयवसको रुषन्तेः शुद्धा अपस्वप्रपाणे बिबन्तेः मावस्तेन येषतमाघशकुंसः परिवोहेते रुद्रस्य भृञ्ज्यात् उपेतमुपपर्चनौ आशुघोषोपपृच्छ्यताम् उपर्षभस्य रेतसे उपेन्द्रतपवीर्ये ओम श्री गोमाताय नमः। जय गोमाता को जय, भारत माता को जय।